व्यापारं चतुराननैकविहृतौ व्याकुर्वती कुर्वती रुद्राक्षग्रहणं महेशि सततं वागुर्मिकल्लोलिता उत्फुल्लं धवलारविन्दमधरी कृत्य स्फुरन्ती सदा श्रीकामाक्षि सरस्वती विजयते त्वन्मन्दहासप्रभा कर्पूरद्युतितस्तरेण महसा कल्माषयज्ञाननं श्रीकाञ्चीपुरनायिके पतिर्यिव श्रीमन्दहासोऽपि ते आलिङ्गयति पीवरां स्तनतटीं बिम्बाधरं चुम्बति प्रौढं रागभरं व्यनक्ति मनसः धैर्यं धुनीतेतरां वैषद्येन च विश्वतापहरण क्रीडापटीयस्तया पाण्डित्येन पचेलिन्येन जगतां नेत्रोत्सवोत्पादने कामाक्षी स्मितकन्दलैस्तव तुलाम् आरोढुमुद्योगिनी ज्योत्स्नासौ जलराशिपोषणतया दूष्यां प्रपन्ना दशां लावण्याम्बुजिनी मृणालवलयैः शृङ्गारगन्धद्विभ ग्रामण्यश्रुतिचामरैस्तरुणिम स्वाराज्यतेजोङ्कुरैः आनन्दामृतसिन्धु वीचिपृषतैः आस्याब्जहंसैस्तव श्रीकामाक्षि मतानमन्दहसितैः मत्कम्मनकल्मषम् उत्तुङ्गस्तनमण्डली परिचलन् माणिक्यहारच्छटा चञ्चच्चोनिमपुञ्जमध्यसरणिं मातः परिष्कुर्वती या वै दग्ध्यमुपैदि शङ्करजटा कान्तारवाटीपतत् स्वर्वापीपयसस्मितद्युतिरसौ कामाक्षि ते मञ्जुळा सन्नाम ऐकजशाजनेन सुलभं संसूचयन्ती शनैः उत्तुङ्गस्य चिरादनुग्रहतरः उत्पत्स्यमानं फलं प्रातं येन विकस्वरा कुसुमवत् प्रागल्भ्यमभ्येयुषी कामाक्षी स्मितचातुरी तव मम क्षेमङ्करी कल्पतां दानुष्काग्रसरस्य लोलकुटिल भ्रूलेखया बिभ्रतः लीलालोकशिलीमुखं नववयः साम्राज्यलक्ष्मीपुषः जेतुं मन्मथमर्तिनं जननि ते कामाक्षि हासस्वयं वल्गुर्विभ्रमभूभृतो वितनुते सेनापतिप्रक्रियां यन्नाकम्पतकालकूटकबली कारे चुचुम्भेन यद् ग्लान्या चक्षुषिरूषितानलसिके रुद्रस्य तत्तादृशं चेतो यत्प्रसभं स्मरज्वरशिखी ज्वालेन लेलिह्यते
तत्कामाक्षि तव स्मितांशुकलिका हेलाभवं प्राभवम् सम्भिन्नेव सुपर्वलोकतटिनी वीचीचयैर्यामुनैः सम्मेश्रेव शशाङ्कदीप्तिलहरी नीलैर्महानीरतैः कामाक्षी स्फुरिता तव स्मितरुचिः कालाञ्जनस्पर्धिना कालिम्ना कचरोचिषां व्यतिकरी काञ्चिद्दशामश्नुते जानीमो जगदीश्वर प्रणयिनी त्वन्मन्दहासप्रभां श्रीकामाक्षि सरोजिनीम् अभिनवः येषा यतः सर्वदा आस्येन्दोरवलोकने पशुपतेः अभ्येदि संफुल्लतां तन्त्रालोस्तदभावयेव तनुते तद्वैपरीत्यक्रमम् यान्ति लोहितिमानमभ्रतटिनी धातुच्छटाकर्धमैः भान्ति बालगभस्तिमालिकिरणैः मेघावली शारदी बिम्बोष्टद्युतिपुञ्जचुम्बनकलां शोणायमानेन ते कामाक्षि स्मितरोचिषा समदशा मारोढमाकाङ्क्षति श्रीकामाक्षि मुखेन्दुभूषणमिदं मन्दस्मितं तावकं नेत्रानन्दकरं तथा हि मकरः गच्छेद्यथातिग्मतां शीतं देवि तथा यथा हिमजलं सन्तापमुद्रास्पदं श्वेतं किञ्च तथा यथा मलिनतां दत्ते च मुक्तामणिः त्वन्मन्दस्मितमञ्जरीं प्रसृमरां कामाक्षि चन्द्रातपं सन्ततमामनन्त्यमलता तल्लक्षणं लक्ष्यते अस्माकं न धुनोति तापमधिकं धुनोति नाभ्यन्तरं ध्वान्तं तत्खलु दुःखिनो वयमिदं केनेति नो विद्महे नम्रस्य प्रणयप्ररूढकलह छेदाय पादाब्जयोः मन्दं चन्द्रकिशोरशेखरमनेः कामाक्षि रागेण ते बन्दूकप्रसवश्रियं जितवतः बंहीयसीं तादृशीं बिम्बोष्टस्य रुचिं निरस्य हसित त्योत्स्ना वयस्यायते मुक्तानां परिमोचनं विदधतः तत्प्रीतिनिष्पादिनी भूयो धूरत एव धूतमरुतः तत्पालनं तन्वती उद्भूतस्य जलान्तरादविरतं तद्धूरतां जग्मुषी कामाक्षि स्मितमञ्जरी तव कथं कम्भोस्तुलामश्नुते श्रीकामाक्षि तव स्मितद्युतिजरी वैदग्ध्यलीलायितं पश्यन्तोऽपि निरन्तरं सुविमलं मन्या जगन्मण्डले
लोकं हासयितुं किमर्थमनिशं प्राकाश्यमातान्वते मन्दाक्षं विरहय्य मङ्गलतरं मन्दारचन्द्रादयः क्षीराब्धिरपि शैलराजतनयी त्वन्मन्दहासस्य च श्रीकामाक्षि बलक्षिमोदयनिदेये किञ्चिद्भिदां ब्रूमये एकस्मै पुरुषाय देवि स ददौ लक्ष्मीं कदाचित् पुरा सर्वेभ्योऽपि दधाध्यसौ तु सततं लक्ष्मीं च वागीश्वरीम् श्रीकाञ्चीपुररत्नदीपकलिके तान्येव मेनात्मजे चाकोरानि कुलानि देवि सुतरां धन्यानि मन्यामहे कम्पातीरकुटुम्बचङ्क्रमकला चुञ्चूनि चञ्चूपटैः नित्यं यानि तव स्मितेन्दुमहसाम् आस्वादमातन्वती शैत्यप्रक्रममाश्रितोऽपि नमतां जाढ्यप्रतां धूनयन् नैर्मल्यं परमं गतोऽपि गिरिशं रागाकुलं चारयन् लीलालापपुरःसरोऽपि सततं वाचं यमान् प्रीणयन् कामाक्षि स्मितरोचिषां तव समुल्लासः कथं वर्ण्यते श्रोणी चञ्चलमेकलामुखरितं लीलागतं मन्तरं भ्रूवल्लीचलनं कटाक्षवलनं मन्दाक्षवीक्षाचनं यद्वै दग्ध्यमुखेन मन्मथरिपुं सम्मोहयन्त्यञ्जसा श्रीकामाक्षि तव स्मिताय सततं तस्मै नमस्कुर्महे श्रीकामाक्षि मनोज्ञमन्दहसित ज्योतिष्प्ररोहे तव स्फीतश्वेतिमसार्वभौमसरणी प्रागल्भ्यमभ्येयुषी चन्द्रोऽयं युवराजतां कलयते चेटीदुरं चन्द्रिका शुद्धा सा च सुधाझरी सहकरी साधर्म्यमालम्भते ज्योत्स्ना किं तनुते फलं तनुमताम् औष्ण्यप्रशान्तिं विना त्वन्मन्दस्मितरोचिषा तनुमतां कामाक्षिरोचिष्णुना सन्तापो विनिवार्यते नववयः प्राचुर्यमङ्कुर्यते सौन्दर्यं परिपूर्यते जगति सा कीर्तिश्च सञ्चार्यते वैमल्यं कुमुदश्रियां हिमरुचः कान्त्यैव सन्दुक्ष्यते ज्योत्स्नारोचिरपि प्रदोषसमयं प्राप्यैव सम्पद्यते स्वच्छत्वं नवमौक्तिकस्य परमं संस्कारतो दृश्यते कामाक्ष्याः स्मितदीदितेर्विशदिमा नैसर्गिको भासते प्राकाश्यं परमेश्वर प्रणयिनी त्वन्मन्दहासश्रियः श्रीकामाक्षि मम क्षिणोतु ममता वैचक्षिणीमक्षयां
यद्भिर्येव निलीयते हिमकरः मेघोधरे शुक्किका गर्भे मौक्तिकमण्डली च सरसी मध्ये मृणाली च सा हेरम्बे च गुहे च हर्षभरितं वात्सल्यमङ्कुरयत् मारद्रोहिणि पूरुषे सह भुवं प्रेमाङ्कुरं व्यञ्जयत् आनम्रेषु जनेषु पूर्णकरुणा वैदग्ध्यमुत्तालयत् कामाक्षी स्मितमञ्जसा तव कथं कारं मया कथ्यते संक्रुद्धद्विजराजकोऽप्यविरतं कुर्वन् विजयसङ्गमं वाणी पद्धति दूरगोपि सततं तत्साहचर्यं वहन् अश्रान्तं पशुदुर्लभोऽपि कलयन् पत्यौ पशूनां रतिं श्रीकामाक्षि तव स्मितामृतरस स्यान्दो मयि स्पन्दतां श्रीकामाक्षि महेश्वरी निरुपम प्रेमाङ्कुरप्रक्रमं नित्यं यः प्रकटीकरोति सहजाम् उन्निद्रयन्माधुरीं तत्तादृक्तव मन्दहासमहिमा मातः कथं मानितां तन्मूर्ध्नासुरनिम्नगां च कलिकाम् इन्दोश्च तां निन्दति ये माधुर्यविहारमण्डपभुवः ये शैत्यमुद्राकरा ये वैषध्यदशा सुभगाः ते मन्दहासाङ्कुराम् कामाक्ष्याः सहजं गुणत्रयमिदं पर्यायतः कुर्वतां वाणी कुम्भनडम्बरे च हृदये कीर्तिप्ररोहे च मे कामाक्ष्या मृदुलस्मितां शुनिकराः दाक्षान्तके वीक्षणे मन्दाक्षग्रहिलाहि मध्युति मयूगाक्षेपदीक्षाङ्कुराः दाक्ष्यं पक्ष्मलयन्तु माक्षिकगुड द्राक्षाभवं वाक्षु मे सूक्ष्मं मोक्षपथं निरीक्षितुमपि प्रक्षालयेयुर्मनः जात्या शीतलशीतलानि मधुरानि एतानि पूतानि ते गाङ्गानीव पयांसि देवि पटलानि अल्पस्मितज्योतिषां येन पङ्कपरम्परा मलिनतां एकाम्रनाथप्रिये प्रज्ञानात् सुतरां मदीयदिशनां प्रक्षालयन्तु क्षणात् अश्रान्तं परतन्त्रितः पशुपतिः त्वन्मन्दहासाङ्कुरैः श्रीकामाक्षि तदीयवर्णसमता सङ्गेन शङ्कामहे इन्दुं नाकधुनीं च शेखरयते मालां च दत्ते नवैः वैकुण्ठैरवकुण्ठनं च कुरुते धूलीचयैर्भास्मनैः श्रीकाञ्चीपुरदेवते मृदुवचः
सौरभ्यमुद्रास्पदं प्रौढप्रेमलतानवीनकुसुमं मन्दस्मितं तावकं मन्दं कन्दलतिप्रियस्य वदना लोके समाभाषणे श्लक्ष्णे कुड्मलतिप्ररूढपुलके चाश्लेषणे पुल्लति किं त्रैस्रोतसमम्बिके परिणतं स्रोतश्चतुर्थं नवं पीयूषस्य समस्ततापहरणं किं वा द्वितीयं वपुः किं स्वीद्वन्निकटं गतं मधुरिम अभ्यासाय गव्यं पयग श्रीकाञ्चीपुरनायक प्रियतमे मन्दस्मितं तावकम् भूषावक्त्रसरोरुहस्य सहजा वाचां सखी शाश्वती नीवि विभ्रमसन्ततेः पशुपतेः सौतीदृशां पारणा जीवातुर्मदनश्रियशशिरुजेः उच्चाटनी देवता श्रीकामाक्षि गिरामभूमिमयते हासप्रभा मञ्जरी सूक्तिष्वेतिमकन्धलस्य वसतिः शृङ्गारसारश्रियः पूर्तिसूक्तिजरीरसस्य लहरी कारुण्यपातो निधेः वाटी काचन कौसुमी मधुरिम स्वाराज्यलक्ष्म्यास्तव श्रीकामाक्षि ममास्तु मङ्गलकरी हासप्रभा चातुरी जन्तूनां जनिदुःखमृत्युलहरी सन्तापनं कृन्ततः प्रौढानुग्रहपूर्णशीतलरुचः नित्योदयं बिभ्रतः श्रीकामाक्षि विसृद्भरा इव करा हासाङ्कुरास्ते हठात् आलोकेन निहन्युरन्ततमसः तोमस्य मे सन्ततिम् उत्तुङ्गस्तनमण्डलस्य विलस लावण्यलीलानटीरङ्गस्य स्फुटमूर्ध्वसीमनिमुहुः प्राकाश्यमभ्येयुषी श्रीकामाक्षि तव स्मितद्युतिततिः बिम्बोष्टकान्त्यङ्कुरैः चित्रां विद्रुममुद्रितां वितनुते मौक्तिं वितानश्रियम् स्वाभाव्यात् तव वक्त्रं एव ललितं सन्दोषसम्पादनं शम्भोः किं पुनरञ्चितस्मितरुचः पाण्डित्यपात्रीकृतम् अम्बोजं स्वत एव सर्वजगतां चक्षुप्रियां भावुकं कामाक्षि स्फुरिते शरद्विकसिते कीदृग्विधं भ्राजते पुंपिर्निर्मलमानसैर्विदधति मैत्रीं दृढं निर्मलां लब्ध्वा कर्मलयं च निर्मलतरां कीर्तिं लभन्तेतरां सूक्तिं पक्ष्मलयन्ति निर्मलतमां येत्तावकाः सेवकाः तत्कामाक्षि तव स्मितस्य कलया नैर्मल्यसीमानि देहि आकर्षन्नयनानि नाकिसदसां शैत्येन संस्तम्भयन्
इन्दुं किञ्च विमोहयन् पशुपतिं विश्वार्तिमुच्चाटयन् हिंसत्संसृतिडम्बरं तव शिवे हासाह्वयो मान्त्रिकः श्रीकामाक्षि मदीयमानसतमो विद्वेषणे चेष्टताम् क्षेपीयः क्षपयन्तु कल्मषभयानि अस्माकमल्पस्मितज्योतिर्मण्डलसङ्क्रमास्तव शिवे कामाक्षि रोचिष्णवः पीडा कर्मटकर्म घर्म समय व्यापारतापानल श्रीपादानवहर्षवर्षणसुधा स्रोतस्विनीशीकराः श्रीकामाक्षि तव स्मितैन्धवमहः पूरे परिस्फूर्जति प्रौढां वारिधि चातुरीं कलयते भक्तात्मनां प्रातिभं दौर्गध्यप्रसरास्तमः पटलिका साधर्म्यमाबिभ्रते सर्वं कैरवसागचर्यपदवी रीतिं विधत्ते परम् मन्दारादिषु मन्मतारि महिषी प्राकाश्यरीतिं निजां कादाचित्ततया विशङ्क्य बहुशः वैषद्यमुद्रा गुणः श्रीकामाक्षि तदीयसङ्गमकला मन्दीभवत्कौतुकः सातत्येन तव स्मिते वितनुते स्वैरासनावासनाम् इन्दानि भववीतिहोत्र निवहे कर्मौघचण्डानिल प्रौढिं न बहुलीकृते निपतितं सन्तापचिन्ताकुलं माधर्मां परिषिञ्च किञ्चिदमलैः पीयूषवर्षैरिव श्रीकामाक्षि तव स्मितद्युतिगणैः शैशीर्यलीलाकरैः भाषाया रसनाग्रकेलनजुषः शृङ्गारमुद्रा सखी लीलाजातरते सुखेन नियमः नानायमेनात्मजे श्रीकामाक्षि सुधामयीव शिशिरा स्रोतस्विनीतावकी गाढानन्दतरङ्गिता विजयते हासप्रभा चातुरी सन्तापं विरलीकरोतु सकलं कामाक्षि मच्चेतना मज्जन्ती मधुरस्मितामरधुनी कल्लोलजालेषु ते नैरन्त्र्यं उपेत्य मन्मथमरुल्लोलेषु येषु स्फुटं प्रेमेन्तुः प्रतिबिम्बितो वितनुते कौतूहलं धूर्जटेः चेतः क्षीरपयोधिमन्तरचलद् रागाख्यमन्ताचल क्षोभव्यापृतिसम्भवां जननि ते मन्दस्मितश्रीसुधां स्वादं स्वादमुदीतकौतुकरसा नेत्रत्रयी शाङ्करी श्रीकामाक्षि निरन्तरं परिणमत् आनन्दवीचीमयी आलोके तव पञ्चसायकरिभोः उद्धाम कौतूहल प्रेङ्कन्मारुतघट्टन प्रचलिता आनन्ददुग्धाम्बुदेः काचिद्वीचुरुदञ्चति प्रतिनवां
संवित्प्ररोहात्मिकां तां कामाक्षि कवीश्वरास्मितमिति व्याकुर्वते सर्वदा। सूक्तिशीलयते किमधृतनये मन्दस्मिता ते मुहुः माधुर्यागमसम्प्रदायमथवा सूक्तेर्नुमन्दस्मितम् इत्थं कामपि गागते मम मनः सन्देहमार्गभ्रमिं श्रीकामाक्षि न पारमार्थ सरणी स्फूर्तौ निधत्ते पदम् क्रीडालोलकृपासरोरुहमुखी सौदाङ्घनेभ्यः कवि श्रेणी वाक्परिपाटिकामृतझरी सूतिगृहेभ्यः शिवे निर्वाणाङ्कुरसार्वभौमपदवी सिंहासनेभ्यस्तव श्रीकामाक्षि मनोज्ञमन्दहसित ज्योतिष्कनेभ्यो नमः। आर्यां एव विभावयन् मनसि यः पादारविन्दं पुरः पश्यन्नारभते स्तुतिं स नियतं लब्ध्वा कटाक्षच्छविं कामाक्ष्यां मृदुलस्मितां शूलहरी ज्योत्स्नावयस्यान्विताम् आरोहत्यपवर्गसौधवल्लभी आनन्दवीचीमयीम्। ॐ मन्दस्मितशतकं सम्पूर्णम्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते नारायणि नमोऽस्तुते। क्षमास्तोत्रम्। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवी माहेश्वरि नमोऽस्तुते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वरी। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष मां जगदीश्वरी। हरिः ओं। श्रीजगदम्बार्पणमस्तु।